पर्यायोक्तं तु गम्यस्य वचो भङ्ग्यन्तराश्रयम् नमस्तस्मै कृतोयेन मुधा राहुवधूकुचो। पर्यायोक्त अलङ्कारः भवति, अर्थात् गम्यस्य वचः, गम्यस्य इत्यस्य योऽयम् अर्थः अस्माभिः विवक्षितः तादृशस्य अर्थस्य भङ्ग्यन्तराश्रयं वचः विवक्षितादपि चारुतरेण प्रकारेण अर्थात सुंदर प्रकारेण अभिधानं पर्यायोक्तम्। अर्थात योऽयमर्थः अस्माभिः अभिलपितुम् इष्टः सः अर्थः यदि भङ्ग्यन्तरेण कथ्यते तदानीं पर्यायोक्तालङ्कारः भवति। इदानीं येन राहुवधू कुचौ मुधा व्यर्थौ कृतौ, राहुः वर्तते, केतुः वर्तते। राहुः इति ग्रहस्य नामधेयम्, एवञ्च राहुः वर्तते, केतुः वर्तते। राहोः किम् अभूत्? शिरोमात्र अवशेषत्वं राहोः। राहोः अयं रुण्डः इत्युच्यते, शिरः। शिरः एव अवशिष्टं वर्तते। इतः अन्यः भागः यः वर्तते स तु भागः शरीरस्य नास्ति। कुतः? यदा सः अमृतं पीतवान् तदानीं सुदर्शनचक्रेण भगवान् हरिः तस्य कण्ठम् अच्छिनत्, चिच्छेद। अतः मुखभागे शिरोभागे अमृतस्पर्शात् तथैव अवशिष्टम्। पुनः अधोभागः नष्टः। अतः इदानीम् एवम् उच्यते। इदानीं शिरोमात्र अवशेषकारणात् येन राहुवधू कुचौ मुधा व्यर्थौ कृतौ, राहुः वर्तते, तस्या पत्नी वर्तते, तस्याः पत्न्याः यौ स्तनौ वर्तेते तौ स्तनौ व्यर्थीभूतौ। इदानीं कुतः? राहोः हस्तः एव नास्ति। हस्त अभावात् तत्पत्न्याः उभौ अपि कुचौ अन्येन सम्मर्दनं न प्राप्तवन्तौ इति दृष्ट्या अतः तौ कुचौ व्यर्थीभूतौ। येन कृतं, येन एतादृश व्यवहारः कृतः तस्मै नमः। अर्थात् राहोः शिरोमात्र अवशेषत्व कारणात् तस्मै नमः, तस्मात् वासुदेवाय नमः तस्मै इति अत्र उदाहरणं दत्तम्। अत्र स्व असाधारण रूपेण वासुदेवत्वेन गम्यस्य भगवतः भङ्ग्यन्तरेण राहुवधू कुच वैयर्त्यकारित्वेन अभिधानात् अत्र पर्यायोक्त लक्षणसमन्वयः, अतः पर्यायोक्त अलङ्कारः इति अत्र उच्यते। साक्षात् वासुदेवस्य नमः नमस्कारः इति कथनं विहाय कीदृशः वासुदेवः, वासुदेवस्य नाम्नः अत्र ग्रहणमेव न कृतं, तस्य नाम्नः उल्लेखनं न कृतं, परन्तु येन राहुवधू कुचौ मुधा कृतौ तस्मै नमः। एवं कथनेन येन वासुदेवेन हरिणा एव राहोः वधूः या वर्तते तस्याः कुचौ व्यर्थीभूतौ, अतः तस्मै वासुदेवाय नमः इति उच्यते। कुतः? तस्य पतेः शिरोमात्र अवशेषकारणात्
बाहूनाम् अभावात् तत्र व्यर्थता इति अस्माभिः ज्ञायते. Where the idea intend to be conveyed is expressed in a more figurative manner, so the figure of speech is called Paryayaktam. I salute him who made the breasts of Rahu's wife purposeless. So this is the example. Here the idea of Vasudeva intended to be conveyed in distinct form. It is expressed figuratively as one who made the breasts of Rahu's wife useless and hence Paryayuktam Alankaraha. Evancha अत्र पर्यायोक्त अलङ्कारः इति उच्यते. अस्यैव अपरम् उदाहरणम्, अन्यद् उदाहरणं पश्यामः. तत्रापि एवमेव. लोकं पश्यति यस्याङ्घ्रिः, सः यस्याङ्घ्रिं न पश्यति, ताभ्याम् अपरिच्छेद्य विद्या विश्वगुरोस्तव. यस्याः यस्याङ्घ्रिः लोकं पश्यति यस्याङ्घ्रिः, स यस्याङ्घ्रिं न पश्यति इति वर्तते. अत्र यस्य इत्यस्य अक्षपादः इति वर्तते. खणादः अक्षपादः द्वौ अपि तर्कशास्त्रस्य प्रवर्तकौ. न्यायशास्त्रस्य प्रवर्तकः एकः, वैशेषिकशास्त्रस्य प्रवर्तकः अन्यः. अतः अयम् अक्षपादः वर्तते, सः वैशेषिकशास्त्रस्य प्रवर्तको वर्तते. तस्य अंग्रिः लोकं पश्यति, तस्य अंग्रिः लोकं पश्यति. स च लोकः यस्य पतञ्जलेः, आदिशेषावतारस्य पतञ्जलेः अंग्रिं न पश्यति, ताभ्यां गौतम पतञ्जलिभ्यां विश्वगुरोः तव विद्या अपरिच्छेद्या इत्यत्र स्व असाधारण रूपाभ्याम् अक्षपादत्व पतञ्जलित्वाभ्यां गम्यौ रूपान्तराभ्याम् अभिहितौ इति पर्यायोक्तम्. अत्र किमुच्यते? कश्चन गुरुः वर्तते. सः कस्य गुरुः? अक्षपादस्य गुरुः, पतञ्जलेः अपि गुरुः. एवञ्च सः विश्वगुरुः वर्तते. विश्वगुरोः तव विद्या अपरिच्छेद्या. तव विद्या कथं वर्तते? परिच्छेत्तुं नार्हति. अर्थात् येन केनापि एतावदेव वर्तते इयं विद्या इति वक्तुं न शक्यते. अत्यन्तं विस्तृतरूपेण वर्तते विद्या इति अत्र उच्यते. एतस्मिन् सन्दर्भे किमुच्यते? तम् उद्दिश्य, तं गुरुम् उद्दिश्य पतञ्जलेः गुरुः भवान्, अक्षपादस्य गुरुः भवान् इति अक्षपादशब्देन अक्षपादं, पतञ्जलिशब्देन पतञ्जलिं वा साक्षात् ग्रहणम् अत्र न कृतम्. किन्तु एवमुच्यते, अक्षपादस्य अक्षपादस्य अंग्रिः लोकं पश्यति इति उच्यते. अक्षपादस्य अंग्रिः लोकं पश्यति अर्थात् अयं लोकः वर्तते, जनः वर्तते. जनं लोकं कः पश्यति? अक्षपादस्य अंग्रिः पश्यति. स च लोकः यस्य पतञ्जलेः अंग्रिं न पश्यति, आदिशेषावतारस्य अंग्रिं न पश्यति. एवञ्च गौतम पतञ्जलि अक्षपादः कः? गौतमः. गौतमः न्यायशास्त्रस्य प्रवर्तकः.
कणादः वैशेषिकशास्त्रस्य प्रवर्तकः एवञ्च गौतमपतञ्जलिभ्यां विश्वगुरोः तव विद्या अपरिच्छेद्या तैः अपि विश्वगुरुः भवान् वर्तते तव विद्या कियती तव विद्या इति ताभ्यामपि परिच्छेत्तुं न शक्या इति अत्र उच्यते। अत्र अक्षपादः गौतमः अथवा पतञ्जलिः इति शब्देन उभयोः ग्रहणं विना लोकं पश्यति यस्याङ्घ्रिः स यस्याङ्घ्रिं न पश्यति इति भङ्ग्यन्तरेण उक्तम्। अतः अत्र पर्यायोक्तालङ्कारः। एवं कुतः उक्तम्? किम् उक्तम् अत्र? यस्य अङ्घ्रिः लोकं पश्यति इति उक्तम्। यस्य पादः लोकं पश्यति इति उक्तम्। किं तस्य पादः कथं लोकं कथं पश्यति? जनं कथं पश्यति तस्य पादः इति चेत् नैव तस्य तस्मिन् पादे पुनः चक्षुः वर्तते। अतः अयं पादः लोकं पश्यति जगत् पश्यति इत्यर्थः। किं पादे किं चक्षुर्वर्तते वा नयनमस्ति वा इति चेत् नैव। तव नाम्नि तदुक्तं किल अक्षपादः इति वर्तते। अक्षपादः इत्यस्य अर्थः कः? पादे अक्षं पादे यस्य अक्षं वर्तते अतः अक्षपादः इति भवति। एवञ्च नामधेये पुनः अक्षपाद इति नामधेये पुनः तादृश अर्थः स्फुरितो वर्तते इति दृष्ट्या तत् स्वीकृत्य यस्याङ्घ्रिः लोकं पश्यति इति उक्तम्। अनन्तरं यस्याङ्घ्रिं न पश्यति लोकः, लोकः अर्थात् जनः, यस्य अङ्घ्रिं न पश्यति, यस्य पतञ्जलेः अङ्घ्रिं पादं न पश्यति इति उक्तम्। कुतः? पतञ्जलिः शेषस्य अवतारः इति प्रथा वर्तते। शेषः कश्चन सर्पविशेषः, सर्पाणाम् अधिपतिः शेषः। सर्पस्य पुनः पादौ न स्तः अथवा पादाः न सन्ति। अतः यस्य अङ्घ्रिं लोकः न पश्यति इति उक्तम्। एवञ्च यस्य पतञ्जलेः अङ्घ्रिं पादं लोकः न पश्यति। यतः पादस्य विद्यमानत्वे दर्शनं शक्यम्। यदि पादः एव न भवति कथं लोकः तस्य पादं पश्यति इति दृष्ट्या एवम्। एवञ्च यस्य पादं लोकः न पश्यति इति कथनेन अयं पतञ्जलिः इति अस्माकं मनसि ज्ञायते। कुतः? पतञ्जलिः शेषस्य अवतारः। अनन्तरम् अक्षपादः इति वर्तते। अक्षपादः इत्यत्र पादयोः अक्षम् अक्षपादः इति भवति। अतः अक्षपाद इति शब्दे तथा वर्तते। अतः यस्य अङ्घ्रिः लोकं पश्यति इति उक्तम्। पादे यदि अक्षं भवति तर्हि लोकं द्रष्टुं शक्यते। अतः यस्याङ्घ्रिः लोकं पश्यति, यस्य अङ्घ्रिं लोकः न पश्यति ताभ्यामपि विश्वगुरोः तव विद्या अपरिच्छेद्या इति कविः कस्यचन गुरोः प्रशंसां करोति। कश्चित् गुरुः वर्तते, अर्थात् सः व्याकरणशास्त्रस्य प्रवर्तकः भाष्यकारः वर्तते पतञ्जलिः, नवीनन्यायशास्त्रस्य प्रवर्तको वर्तते गौतमः। ताभ्यामपि अस्य गुरोः कियद्विद्या वर्तते इति ज्ञातुं न शक्यते इति कथनात् अत्र पर्यायोक्तालङ्कारः। अत्र पर्यायोक्तत्वं कुत्र? पतञ्जलिः
इति पतञ्जलिनामकपुरुषस्य पतञ्जलिशब्देन अकथयित्वा यस्याङ्घ्रिः लोकं पश्यति अथवा यस्याङ्घ्रिं लोकः न पश्यति इति शब्देन कथनात् अत्र पर्याययुक्तालङ्कारः। भङ्ग्यन्तरेण कथनं कथं भङ्ग्यन्तरेण भो विज्ञान महास्वामीजी रष्या प्रदेशे इस्कान् संस्थां योः व्यापकरूपेण प्रचारं कृतवान् तस्मै नमो नमः इति भङ्ग्यन्तरेण यदि उच्यते कः इति न उच्यते। अतः तदानीं पर्यायोक्तालङ्कारः भवति इत्यर्थः। अन्यत् सर्वं समीचीनं वा? समीचीनं, सर्वं समीचीनं। सर्वं समीचीनम्। इदानीं भारतदेशे वा? उज्बेकिस्तान् ताश्केन्त् मध्ये, ताश्केन्त् नगरे मध्ये। परन्तु हिंदी very soon I will come back in 1 week, in 10 days. दिनान् अनन्तरं भारतदेशे आगमिष्यामि। तस् पुस्तकम् अत्यन्तं समीचीनं वर्तते। मया यद् दत्तं भगवद्गीता पुस्तकम् अत्यन्तं समीचीनं। अत्यन्तं समीचीनं वर्तते। तत्र प्रतिपदस्य अर्थः सम्यक् विवृतो वर्तते। प्रतिश्लोकस्य भावः सम्यक् आविष्कृतो वर्तते। माध्वमतरीत्या मध्वाचार्य भाष्यानुसारी वर्तते। द्वितीयं पर्यायोक्तं तदप्याहुः यत् व्याजेन इष्टसाधनं यामि चूतलतां द्रष्टुं युवाभ्याम् अस्यताम् इह। व्याजेन इत्यस्य अर्थः कः? कार्यान्तरच्छलेन, कार्यान्तरव्याजेन इत्येव उच्यते। कार्यान्तरच्छलेन कार्यान्तरं वर्तते, अहं गच्छामि इति उक्त्वा इष्टस्य अर्थस्य योऽयम् अर्थः अस्माकम् इष्टो वर्तते तस्य अर्थस्य स्वस्य परस्य वा इष्टस्य कार्यस्य साधनम्। इष्टस्य अर्थस्य अथवा इष्टस्य कार्यस्य वा यदि साधनम् उच्यते तर्हि पर्यायोक्तालङ्कारः इति द्वितीयपर्यायोक्तालङ्कारः। कार्यान्तरव्याजेन, कार्यान्तरच्छलेन, कार्यान्तरमिषेण इति संस्कृतभाषायां कार्यान्तरमिषेण, in the form of doing other karya, कार्यान्तरव्याजेन इष्टकार्यसाधनं द्वितीयं पर्यायोक्तम्। अहं चूतलतां द्रष्टुं यामि गच्छामि युवाभ्याम् इह अत्रैव अस्यतां स्थीयताम् इति उदाहरणम्। अत्र सः किं वदति? अहं चूतलतां द्रष्टुं यामि गच्छामि इति उक्तवान्। अन्यौ द्वौ तत्रैव आसाते, तदानीम् उक्तवान् युवाभ्याम् इह अत्रैव आस्यतां स्थीयताम्। अहं पुनः चूतलतां द्रष्टुं यामि गच्छामि इति उक्तवान्। अत्र स्वसन्निधौ लज्जमानयोः नायिकानायकयोः विहाराय विवक्तता विवक्तता संपादनम् इच्छन्ति सखी चूतलता दर्शन व्याजेन
स्वाभीष्टं नायिकानायकयोः इष्टं वा साधयति इति द्वितीयपर्यायोक्तलक्षणसमन्वयः। इदानीं त्रयः जनाः एकस्मिन् प्रदेशे सन्ति। तत्र काचित् नायिका वर्तते, नायकः वर्तते, नायिकायाः सखी अपि तत्रैव वर्तते। तदानीं सखी वदति, सखी किं करोति, कार्यान्तरव्याजेन कार्यान्तरच्छलेन अहं चूतलतां द्रष्टुम् अन्यत्र गच्छामि इति नायिकायाः सखी उक्तवती। कुतः एवं वदति इति चेत् यद्यहम् अत्र भवामि तर्हि नायिकायाः नायकस्य च परस्पर विहर्तुम् अत्र अवकाशो न भवति। अतः अहम् अन्यत्र यदि गच्छामि तर्हि अनयोः मध्ये प्रेमव्यवहारः, प्रेमसल्लापः अथवा यत्किमपि अत्र भवितुमर्हति। तस्य अवकाशं मया देयम् इति भावनया सा सखी किं कृतवती, अहं चूतलतां द्रष्टुं गच्छामि इति कार्यान्तरव्याजेन इष्टं साधयितुं, कस्य इष्टं, नायिका नायकयोः यदिष्टं परस्परमेलनं सम्भाषणम् इत्यादिकं तदर्थम् इष्टं साधयितुम् इयं सखी किं कृतवती, अहं चूतलतां द्रष्टुम् अन्यत्र गच्छामि इत्युक्त्वा अन्यत्र गतवती। एवञ्च एतत् पर्यायोक्त अलङ्कारः इति अत्र उच्यते। परन्तु कुतः एवं क्रियते इति चेत् यदि सखी भवति तस्याः सन्निधौ एतयोः प्रेमसल्लापः भवितुं नार्हति। अतः सा बुद्धिमती इयं सखी चूतलता द्रष्टव्या वर्तते मम, अतः अहं चूतलतां द्रष्टुम् अन्यत्र गच्छामि इति गतवती। So where the fulfillment of one's desire is described to have been achieved under a delightful pretext, it is yet another kind of paryayoktam. I go to see the mango plant. You two remain here. This is the example. This is said by a friend, Saki, who has brought about the union of the lovers and who wishes to provide privacy to them, that she does under the clever pretext of going to see the mango tree. अतः अत्र भङ्ग्यन्तराश्रयेण कार्यान्तर व्याजम् उक्त्वा अन्यत्र सा गतवती। अतः अत्र पर्यायोक्त अलङ्कारः इति उच्यते। देहि मत्कन्दुकं राधे परिधान निगूहितम् इति विस्रंसयन्नीवीं तस्या कृष्णो मुदेस्तु नः। अत्र तदेव स्वाभीष्टम् अथवा परस्य अभीष्टं साधयितुं कार्यान्तरव्याजेन कथनम् इति वर्तते। अत्र कृष्णः एव वदति इदानीं स्वाभीष्टं कृष्णः स्वाभीष्टुं साधयितुम् एवम् उक्तवान्। किमुच्यते? देहि मत्कुन्दकं राधे परिधान निगूहितम् इत्युक्तवान्। हे राधे, मत्कन्दुकं देहि, प्लीज गिव मी माय बॉल। परिधान निगूहितम्, तव वस्त्रेण निगूहितं वर्तते, इट इज कवर्ड by your उत्तरीय, so please give me the kanduka ball
इति विस्रंसयन्नीवीं तस्याः कृष्णः तस्याः नीवीं विस्रंसयन् तस्याः वस्त्रं गृहीत्वा सः आकर्षयन् एवम् उक्तवान् कृष्णः एवं कृतवान् एवञ्च कुतः एवं वदति इति चेत् स्वाभीष्टं साधयितुं कृष्णः एवम् उक्तवान् इति नीवी विस्रंसव्याजेन कन्दुकसद्भावशोधनार्थं नीवी विस्रंसनव्याजेन छलेन कृष्णः स्वाभीष्टं साधयति इति अत्र उच्यते अतः अत्र पर्यायोक्त अलङ्कारः हरे नमः अत्र समाप्तिं कुर्मः इदानीम् अन्यः अलङ्कारः व्याजस्तुत्यलङ्कारः पद्मावती हरे नमः शृणोमि। रेकार्डिंग ऑफ करोतु।